श्रीहरये नमः श्रीहरे नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द। श्रीमद्भागवते प्रथमस्कन्धे सप्तदशोऽध्यायः। सूत उवाच तत्र गोमिथुनं राजा हन्यमानम् अनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनम्। सूत उवाच तत्र गोमिथुनं राजा हन्यमानम् अनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनं। वृषं मृणालधवलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन सीदन्तं शूद्रताडितं। गां च धर्मदुःखां दीनां भृशं शूद्रपदाहतां विवत्सां शाश्रुवदनां क्षामां यवसमिच्छतीं। पप्रच्छ रथमारूढः कार्तस्वरपरिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः। कस्त्वं मच्चरणे लोके बलाद् हंस्य बलान् बली नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः। यस्त्वं कृष्णे गते दूरं सह गाण्डीवधन्वना शोच्योऽसि अशोच्यान् रहसि प्रहरन् वधमर्हसि। त्वं वा मृणालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चित् देवो नः परिखेदयन्। न जादु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतले अनुपदन्त्यस्मिन् विना ते प्राणिनां शुचः। मा सौरभेयानुशुचो व्येतु ते वृषलाद्भयं मारोदीरम्ब भद्रं ते खलानां मयि शास्तरी। यस्य राष्ट्रे प्रजाः सर्वाः त्रस्यन्ते साध्व्यसाधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः। एष राज्ञां परो धर्मो ह्यार्तानाम् आर्तिनिग्रहः। अत एनं वधिष्यामि भूतद्रुहम् असत्तमं को वृश्चत् तव पादान् त्रीन् सौरभेय चतुष्पद। मा भूवं स्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः साधूनाम् अकृतागसाम् आत्मवैरूप्यकर्तारं पार्थानां कीर्तिदूषणं। जने अनागस्य खं युञ्जन् सर्वतोऽस्य च मद्भयं साधूनां भद्रमेव स्यात् असाधुदमने कृते। अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षात् अमर्त्यस्यापि साङ्गतं। राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनं शासतोऽन्यान् यथाशास्त्रम् अनापद्युत्पथानिह। धर्म उवाच एतद्वः पाण्डवेयानां युक्तमार्ताभयं वचः। येषां गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः। न वयं क्लेशबीजानि यतः स्युः पुरुषर्षभ पुरुषं तं विजानीमः वाक्यभेदविमोहिताः। केचित् विकल्पवसना आहुरात्मानम् आत्मनः दैवम् अन्ये परे कर्म स्वभावम् अपरे प्रभुम् अप्रदर्क्याद् अनिर्देश्यात् इति केष्वपि निश्चयः। अत्रानुरूपं राजर्षे विमृश स्वमनीषया। सूत उवाच एवं धर्मे प्रवदति स सम्राट् द्विजसत्तम समाहितेन मनसा विखेदः पर्यचष्टतं। राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपधृक्। यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचसश्चापि भूतानाम् इति निश्चयः। तपः शौचं दया सत्यम् इति पादाः कृते कृताः। अधर्मांशैस्त्रयो भग्नाः स्मयसङ्गमदैस्तव। इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः तं जिगृक्षत्यधर्मोऽयम् अनृतेनैथितः कलिः। इयं च भूर्भगवता न्यासितोरुभरा सति श्रीमद्भिः तत्पदन्यासैः सर्वतः कृतकौतुका। शोचत्यश्रुकला साध्वी
दुर्भगे वोझिताधुना अब्रह्मण्या नृपव्याजाः शूद्रा भोक्ष्यन्ति माम् इति धर्मं महीं चैव सान्द्वयित्वा महारथः निशातम् आददे खड्गं खलये अधर्महेतवे तं जिघांसुम् अभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावथित् श्लोक्यः आह चेदं हसन्निव राजोवाच न ते गुडाकेश यशोधराणां बद्ध्वाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वम् अधर्मबन्धुः त्वां वर्तमानं नरदेवदेहेषु अनुप्रवृत्तोऽयम् अधर्मपूगः लोभोनृतं चौर्यम् अनार्यममुहो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैः यज्ञेश्वरं यज्ञवितानविज्ञाः यस्मिन् हरिर्भगवान् युज्यमानः युज्यामूर्तिर्यजदांशं तनोति कामान् अमोघान् स्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिवैष आत्मा सूत उवाच परीक्षितैवम् आदिष्टः सकलिर्जातवेपतुः तमुद्यतासिम् आहेदं दण्डपाणिम् इवोद्यतं कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौम तवाज्ञया लक्ष्ये तत्र तत्रापि त्वाम् आत्तेषु शरासनं तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठं स्तेऽनुशासनं सूत उवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियः सूना यत्राधर्मश्चतुर्विधः पुनश्च याचमानाय जातरूपमदात् प्रभुः ततो अनृतं मदं कामं रजो वैरं च पञ्चमम् अमूनि पञ्चस्थानानि ह्यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि न्यवसत् तन्निदेशकृते अथैतानि न सेवेत बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् तपःशौचं दयाम् इति प्रतिसन्दथ आश्वास्य महीं च समवर्धयत् स एष एतर्ह्यध्यास्त आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विवक्षता आस्ते अधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् गजाह्वये महाभागः चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।